वचम प्रसन्न वदनं ध्याये सर्वविघ्नोपशान्ते व्यासं वशिष्ठनवतारं शक्ते पौत्रमकामशम् पराशरात्मजं वन्दे शुकदादं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वाय ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमोचते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैशम्पाय उवाच श्रुत्वा धर्मानशेषेण पावनान् सर्वशः युधिष्ठिर शान्तं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं देवतां लोके किं वा वेगं परायणं सुमन्तकं कृमच्छन्तं प्रापयुन्नानवा शुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीविष्णु उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषस्कल्लोत्थितः तमेव चार्चने नित्यं भक्त्या पुरुषभव्ययम् ध्यायं स्तुवन्नमस्तस्य यजमानस्तमेव च अनादिरं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिपो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतबहुभुम् एष वे सर्वधर्मानां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवे रचेन्द्रस्यता परमम्यो महतेज परमम्यो महात्मनः परमम्यो महद्ब्रह्म परमम्यं परायणम् पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां यो यर्पिता यदः सर्वाणि भूतानि भवन्त्यानि युगागमे यस्मिन् च पुनर्यान्ति पुनरेव योक्षे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयावहम् यानि नामानि गौणानि विख्यातानि मात्मनः ऋषिविद्वद्गीतानि तानि वक्षामि भूते ऋषिनाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टप्तकारेव भगवान् देवकी शुभः अमृतां सिद्धो बीजं शक्ते देवकी नन्दनः सामादिरन्तस्य शान्तर्देवनियोज्यते विष्णुं ज्येष्ठं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम श्रोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुसृच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुभो भानुतिबीजं देवकीनन्दन षष्ठेति शक्तिः उद्भक्षोभनो देवति परमो मन्त्रः शाङ्कबन्धरी चक्रीरकीलकं शान्तदम्वादरादरेत्रस्तं वृदान्नपानिरक्षोभेति नेत्रं सुस्वामासामस्वामीति कवचम् आनन्दं परब्रह्मेति योनिः गुरुस्य कालिति दिग्बन्धः श्रीविश्वरूपेति ज्ञानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनामजपे विनियोगः ज्ञानं श्रीरोतन्वद्प्रदेशे शुचिमसत्सैकते मुक्तिकानां माला कृता समस्तस्फटिकमन्दिदेवमूर्तिकैर्मन्दिताङ्गः शुभ्रैरुभैरुभिर्विरचितैर्मुक्तपीयूषवशैः आनन्देन पुन्या दयिता शङ्खपाणिर्मुकुन्दः भूपालो यस्य नाभिर्वेदशून्यश्चन्द्रसूयो
शोचनेत्रे कर्णावासा शिवत्यो दुःखपति नानो यस्य वासे मुक्तिः अन्तस्सं यस्य विश्वं स्वर्ण कल्पो गोधिरन्धर्वदैत्यैः चित्तं मेतं सर्वं अभिशं विष्णुमेतं नमामि ॐ नमो भगवते वासुदेवाय शाताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गजसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्वारकन्यं वन्दे विष्णुभावहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सान्नं कौस्तुकोपासिताङ्गं पुण्यो वेदं पुण्डरीकाक्षं विष्णु वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां हरिभूताय विभुते अनेकरूपरूपाय विष्णवे सर्वविष्णवे शशङ्कचक्रं सहिन्दकुललं कपिलवशं सरसीवेक्षणम् வாழ்த்துக்கள் சாய்கிறேன் சாய்ச்சரன்.